नमः मित्राणि, अहम् अग्रावत् किरण कुमार बालकृष्णः। मम चैनल माय स्टूडेंट्स एजुकेशन मध्ये भवतां सर्वेषां हार्दं स्वागतं करोमि। मित्राणि, एषः वीडियो बालतोषिणी पुस्तिकायाः पाठ्यक्रम द्वितीयस्य एकः भागः अस्ति। मित्राणि, अत्र वयं कः सर्वनामशब्दाः इत्यस्य पाठ्यबिन्दु 1तः 5 पर्यन्तम् अभ्यासं करिष्यामः। उदाहरणं पश्यतु। स्तम्भद्वयम् अपि पूरयतु। उदाहरणमस्ति रामः कः? उत्तरमस्ति रामः दशरथस्य पुत्रः। तदनुसारं वयं वाक्यानि रचयामः। शब्दाः: व्यासः महाभारतं, कुचेलः कृष्णः, वसिष्ठः दशरथः, रामः अयोध्या, रावणः लङ्का इत्यादि। प्रथमवाक्यं प्रश्नार्थकवाक्यं भविष्यति। व्यासः कः? उत्तरं: व्यासः महाभारतस्य लेखकः। कुचेलः कृष्णः। प्रश्नार्थकवाक्यः: कुचेलः कः? उत्तरं: कुचेलः कृष्णस्य मित्रः। कुचेल अर्थात् सुदामा। वसिष्ठः दशरथः। वसिष्ठः कः? वसिष्ठः दशरथस्य कुलगुरुः। रामः अयोध्या। रामः कः? रामः अयोध्यायाः अधिपति। रावणः लङ्का। रावणः कः? रावणः लङ्कायाः अधिपतिः। सूचनामस्ति। उदाहरणं पश्यतु। स्तम्भद्वयमपि पूरयतु। यथा सीता जनकः, तर्हि सीता का? उत्तरमस्ति सीता जनकस्य पुत्री। तदनुसारं निवेदिता विवेकानन्दः। प्रश्नं भविष्यति निवेदिता का? निवेदिता विवेकानन्दस्य शिष्या। सीता रामः। सीता का? सीता रामस्य पत्नी। कौसल्या अयोध्या। कौसल्या का? कौसल्या अयोध्यायाः राज्ञी। कौसल्या लवः। कौसल्या का? कौसल्या लवस्य पितामही। सुनैना लवः। सुनैना का? सुनैना लवस्य मातामही। मित्राणि, एकः कोष्टकः अस्ति। शब्दाः सन्ति रामः, सीता, फलम्। यदि दूरे अस्ति तर्हि सः, सा, तत्। समीपे अस्ति तर्हि एषः, एषा, एतत्। प्रश्नार्थ: कः, का, किं। तदनुसारं रामः, सः रामः। अत्र रामः दूरे अस्ति, तर्हि सः रामः। सीता, सा सीता। सीता दूरे अस्ति, तर्हि सा सीता। तत् फलं। फलं दूरे अस्ति, तर्हि तत् फलम्। समीपे अस्ति तदा एषः रामः इति वाक्यं भविष्यति। एषा सीता समीपे अस्ति, एषा सीता। फलं समीपे अस्ति, अतः एतत् फलम्। चित्रं पश्यतु, वाक्यानि लिखतु। अत्र एकं चित्रमस्ति। उदाहरणमस्ति। एतत् पुस्तकं, तत् व्यजनं। यदि समीपे अस्ति तर्हि एतत्, दूरे अस्ति तर्हि तत्।
प्रथमं वाक्यम् एतत् उपनेत्रम्, एतत् पात्रम्, एतत् पुस्तकम्, एतत् चक्रम्, एतत् तृणम्, एतत् वाहनम्। दूरे तत् व्यजनम्। उदाहरणमस्ति तत् व्यजनम्। वाक्यं भविष्यति तत् चित्रं, तत् नक्षत्रं, तत् पर्णं, तत् व्यजनं, तत् फलं, तत् दूरदर्शनम्। उदाहरणं पश्यतु, वाक्यं लिखतु। बालकः, मातुलः, सेवकः, जनकः, सहोदरः, पाचकः इत्यादीनां शब्दाः सन्ति। समीपे अस्ति तर्हि एषः बालकः, तदनुसारम् एषः मातुलः, एषः सेवकः, एषः जनकः, एषः सहोदरः, एषः पाचकः। दूरे अस्ति तर्हि सः अध्यापकः इति उदाहरणमस्ति। तदनुसारं सः अध्यापकः, सः भिक्षुकः, सः वैद्यः, सः आरक्षकः, सः चालकः इति वाक्यं भविष्यति। मित्राणि, अत्र कोष्टकद्वयमस्ति। कोष्टके शब्दाः सन्ति सखी, माता, पितामही, सहोदरी, सेविका, बालिका। द्वितीयकोष्टके वैद्या, गायिका, राज्ञी, अध्यापिका, नटी, नर्तकी। समीपे अस्ति तर्हि वाक्यं भविष्यति एषा सखी। तदनुसारम् एषा माता, एषा पितामही, एषा सहोदरी, एषा सेविका, एषा बालिका। यदि दूरे अस्ति तर्हि उदाहरणमस्ति सा वैद्या। तदनुसारं सा गायिका, सा राज्ञी, सा अध्यापिका, सा नटी, सा नर्तकी। अद्यतनम् अध्ययनं समाप्तम्। यः पाठः अद्य पठितः तं स्वगृहे पुनः पठन्तु। चैनलम् अनुसृत्य नूतनविषयाणां प्रतीक्षां कुर्वन्तु। धन्यवादः मित्राणि।